अथ रुद्रे शान्ति अध्यायः। हरिः ॐ। रुचं वाचं प्रपद्ये मनो यजुः प्रपद्ये सामप्राण प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानौ यन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु। शन्नो भवतु भुवनस्य यस्पतिः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कयानश्चित्र आभुवदुति सदा वृदः सखा कयाशच्चिट्ठया वृता कस्त्वा सत्यो मदानां मगुहिष्टो मत्सदन्दसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता जरितॄणां शतं भवास्यूतिभिः कया त्वन्न उत्याभि प्रबन्धसे वृखन् कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे चतुष्पदे शन्नो मित्रः शं वरुणः शन्नो भवत्यर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु सूर्यः शन्नः कनिक्रददेव पर्जन्यो अभिवर्षतु अहानिशं भवन्तु नः शगुं रात्रि प्रतिधीयताम् शन्न इन्द्राग्निभवतामवोभिः शन्न इन्द्रावरुणा रातहव्या शन्न इन्द्रापूखणा वाजसातो शमिन्द्रा सोमा सविताय शं योः शं नो देवीरभिष्टय आपो भवन्तु पीतये शं योरभिस्रवन्तु नः स्योना पृथिवी नो भवानृक्षरा निवेशने यच्छानः शर्म सप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमां वो यस्य क्षयाय जिन्वथ आपो जनयथा च नः द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि द्रते द्रगुंहमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे द्रते द्रगुंहमा ज्योक्ते सन्दृशि दिव्यासं ज्योक्ते सन्दृशि जिव्यासं नमस्ते हरसे शोचिषे नमस्ते अस्वर्शिके अन्यांस्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यः गुं शिवो भव
नमस्ते अस्तु विद्यते नमस्ते त्यनयिक्नवे नमस्ते भगवन्नस्तु यत स्वसमीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रीयान् आप औषधयः सन्तु दुर्मित्रीयांस्तस्मै सन्तु योऽस्मां द्वेष्टि यं श वयं द्विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतं मदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् इति रुद्रे शान्ति अध्यायः।